श्रीकृष्णस्तवः। कृष्णं सर्वेश्वरं वन्दे पूर्णं ब्रह्म सनातनं वृन्दावनेश्वरं ज्ञेयं सखिवृन्दैश्च सेवितं कदम्बमञ्जुकुञ्जेषु कालिन्दीतटसंस्थितं राधया सह गोविन्दं नमामि व्रजजीवनम्। केशेन्द्रादि सदाराध्यं श्रुतिकदम्बसंस्तुतं ऋषिमुनीश्वराद्यैश्च समाराध्यं भजे हरिं। व्रजालिमानसे नित्यं शोभितं श्यामसुन्दरं माधुर्यकरुणापूर्ण स्मरामि सततं ह्यदा सौरिसकाशकुञ्जेषु व्रजन्तं राधया सह कोकिलासारिकानादै हर्षितं माधवं भजे। गोवृन्दपृष्ठभागे च गच्छन्तं कृष्णमीश्वरं गोपवृन्दैः सदा सार्धं स्मरन्तं राधिकां भजे। सतां सङ्गीतशास्त्रैश्च प्रगीतं माधवं भजे अतीव करुणापूर्ण विद्वद्भिः समुपासितम्। क्वनन्तं मुरलीवाद्यमतीव मधुरं प्रियं भजेऽहं नित्यशः स्वान्ते श्रीकृष्णं राधया सह। कृष्णस्तवः सुधापूर्णः पराभक्तिप्रदायकः राधा सर्वेश्वराध्येन शरणान्तेन निर्मितः इति श्रीकृष्णस्तवः सम्पूर्णः।